नमस्कारः। अस्माकं न्यायवर्गे भवतां सर्वेषां स्वागतम्। अद्यतनविषयः अस्ति वायोः निरूपणम् इति। अत्र तर्कसङ्ग्रहे अस्ति रूपरहितस्पर्शवान् वायुः, सः द्विविधः, नित्यः अनित्यः च इति। नित्यः परमाणुरूपः, अनित्यः कार्यरूपः, पुनस्त्रिविधः शरीरेन्द्रियविषयभेदात्। शरीरं वायुलोके, इन्द्रियं स्पर्शग्राहकं त्वक् सर्वशरीरवर्ती, विषयः वृक्षादिकम्पनहेतुः। वायुः शरीरान्तसञ्चारिः, वायुः प्राणः स एको अपि उपाधिभेदात् प्राणापानादि संज्ञां लभते। तर्हि तत्र मूले किमस्ति इति चेत् तर्हि मूले किम् अस्ति इति चेत् रूपरहितस्पर्शवान् वायुः। वायुः तादृशं द्रव्यं यस्मिन् रूपं न वर्तते, अतः रूपरहितस्पर्शवान् वायुः इति अत्र उक्तम्। सः द्विविधः, नित्यः अनित्यः। वायुद्विप्रकारकः, नित्यः अनित्यः इति। नित्यः परमाणुरूपः, नित्यः वायुः परमाणुरूपेण भवति। अनित्यः वायुः कार्यरूपः। अस्माकं संसारे कार्यरूपेण वायुः दृश्यते। पुनः त्रिविधः शरीरेन्द्रियविषयभेदात्। अनित्यवायुः पुनः त्रिविधः भवति, शरीरम्, इन्द्रियं, विषयः इति। शरीरं वायुलोके, वायोः शरीरं वायुलोके एव सम्भवति। इन्द्रियं स्पर्शग्राहकं त्वक् सर्वशरीरवर्ती, वायोः इन्द्रियम् इत्युक्ते स्पर्शग्राहकं, इन्द्रियं स्पर्शग्राहकं त्वक् सर्वशरीरवर्ती। इत्युक्ते यः वयं यं स्पर्शं वयं गृह्णीमः, सः स्पर्शः अस्माकं सम्पूर्णशरीरे वर्तते। विषयः वृक्षादिकम्पनहेतुः। वायोः यः विषयः अस्ति सः वृक्षादिकम्पनस्य कारणमस्ति इति। तत्र शरीरान्तसञ्चारी वायुः, अस्माकं शरीरस्य अन्तः यः वायुः सञ्चरति सः प्राणः इति उच्यते। स एको अपि उपाधिभेदात् प्राणापानादि संज्ञां लभते। यद्यपि प्राणः एकः एव, तथापि स्थानभेदेन उपाधिभेदेन सः प्राणः, तस्य प्राणस्य भिन्नभिन्ननामकरणानि भवन्ति। प्राणः, अपानः, व्यानः, उदानः, समानः इति पञ्चनामानि भवन्ति। तर्हि इदानीं तत्र साक्षात् दीपिकां पश्यामः। वायुं निरूपयति रूपरहित इति। आकाशादौ अतिव्याप्तिवारणाय स्पर्शवत् इति, पृथ्व्यादौ अतिव्याप्तिवारणाय रूपरहित इति। ननु प्राणस्य कुत्र अन्तर्भावः इत्यतः आह शरीरेति सचेति। एक एव प्राणः स्थानभेदात् प्राणापानादि शब्दैः व्यवह्रियते इत्यर्थः। स्पर्शानुमेयः वायुः। तथा हि योऽयं वायो वाति सति अनुष्णाशीतस्पर्शः भासते, सः स्पर्शः क्वचित् आश्रितः गुणत्वात् रूपवत्, न च अस्य पृथ्वी आश्रयः उद्भूतस्पर्शवतः पार्थिवस्य उद्भूतरूपवत्व नियमात्, न जलतेजसी अनुष्णाशीतत्वात्, न विभु चतुष्टयं सर्वत्र उपलब्धिप्रसङ्गात्, न मनः परमाणुस्पर्शस्य अतीन्द्रियत्वात्। तस्मात् यः प्रतीयमानः स्पर्शाश्रयः सः वायुः। ननु वायुः प्रत्यक्षस्पर्शाश्रयत्वात् घटवत् इति चेत् न। उद्भूतरूपवत्वस्य उपाधित्वात् यत्र द्रव्यत्वे सति बहिरिन्द्रियप्रत्यक्षत्वं तत्र उद्भूतरूपवत्वम् इति। घटादौ साध्यव्यापकं पक्षे साधनव्यापकत्वं, न च एवं तप्तवारिष्ठतेजसोः अप्रत्यक्षत्वापत्तिः इष्टत्वात्। तस्मात् रूपरहितत्वात् वायुः अप्रत्यक्षः इति अत्र दीपिकायाम् उक्तम्। इदानीं वायोः निरूपणं। वायुः रूपरहितः स्पर्शवान् वायुः इति अत्र उक्तं लक्षणम्।
रूपरहितत्वे सति स्पर्शवान् वायुः इति लक्षणं कृतमस्ति ग्रन्थकारेण। तर्हि इदानीं तत्र केवलं रूपरहितत्वम् इत्येव वयं वदामः, रूपरहितवान् रूपरहितः वायुः इत्येव वयं वदामः चेत् आकाशादौ अतिव्याप्तिः भवति। यतोहि आकाशादिषु आकाशकालदिक् इत्यादिषु आत्मा मनः इत्यादिषु रूपं नास्ति, अतः केवलं रूपरहितः इति वदामः चेत् आकाशे अतिव्याप्तिः आकाशादौ अतिव्याप्तिः भवति। तस्य वारणाय स्पर्शवान् इति दलमपि दातव्यं, रूपरहितस्पर्शवान् वायुः इति वक्तव्यम्। इदानीम् अग्रे उच्यते पृथ्व्यादौ अतिव्याप्तिवारणाय रूपरहितः इति। तर्हि इदानीं केवलम् अत्र स्पर्शवान् वायुः इत्येव वयं वदामः, रूपरहितत्वम् इति वयं त्यजामः, स्पर्शवान् वायुः इति वयं वदामः चेत् तर्हि स्पर्शवत्वं तु पृथ्व्यादिषु वर्तते खलु, पृथ्व्यां जले तेजसि स्पर्शत्वं वर्तते इति कृत्वा तेषु अतिव्याप्तिः भवति। अतः अत्र रूपरहितत्वम् इति वयं वदामः चेत् पृथ्व्यादिषु रूपं वर्तते इति कृत्वा तत्र अतिव्याप्ति पृथ्व्यादिषु अतिव्याप्तिः न भवति। अतः रूपरहितत्वम् इति दलमपि दातव्यं, स्पर्शवान् इति दलमपि दातव्यम्। अतः तस्य लक्षणं वायोः लक्षणं रूपरहितस्पर्शवान् वायुः। इदानीं तत्र अत्र ननु प्राणस्य कुत्र अन्तर्भावः इत्यतः आह शरीरेपि प्राणः इति यदुक्तं तत् कुत्र वायुस्वरूपं प्राणः कुत्र अन्तर्भवति इति चेत् अस्माकं शरीरेषु अन्तर्भवति। एकः एव प्राणः स्थानभेदात् प्राण अपानादि शब्दैः व्यवह्रियते इत्यर्थः। प्राणः तु एकः एव, अस्माकं शरीरे यः प्राणः वर्तते सर्वशरीरसञ्चारी सः एकः एव, परन्तु स्थानभेदात् तेषां भिन्नभिन्ननामकरणं भवति, प्राणापान व्यान उदान समान इति। स्पर्शानुमेयः वायुः, वायोः प्रत्यक्षं चक्षुषा न भवति, सः वायुः स्पर्शेन एव अस्माभिः अनुमीयते, वायोः प्रत्यक्षं न भवति। तत्र स्पर्शेन वायुः स्पर्शस्य आश्रयः कश्चन अस्ति इति अस्माभिः अनुभूयते अनुमीयते। अतः यद्यपि वायोः प्रत्यक्षं नास्ति तथापि स्पर्शस्य प्रत्यक्षमस्ति इति कृत्वा स्पर्शः इति एकः गुणः, तस्य आश्रयः वायुः इति अस्माभिः अनुमीयते। अतः स्पर्शानुमेयः वायुः। तथा हि योऽयं वायौ वाति सति अनुष्णाशीतस्पर्शः भासते, सः स्पर्शः क्वचित् आश्रितः गुणत्वात् रूपवत्। यदा वायुः वाति तदा अनुष्णाशीतस्पर्शस्य अनुभवः भवति। तर्हि सः स्पर्शः कश्चन गुणः अस्ति, तर्हि तादृशगुणस्य कश्चन आश्रयः अवश्यमेव भवति। द्रव्यस्य गुणः तथा एव न तिष्ठति, गुणस्य आश्रयः कश्चन किञ्चित् द्रव्यम् अवश्यमेव भवति। तर्हि इदानीं स्पर्शस्य आश्रयः स्पर्शम् आश्रयितुं तत्र किञ्चित् द्रव्यम् अवश्यं भवति, यतोहि स्पर्शः इति गुणः, यथा रूपस्य विषये अस्माभिः दृष्टं, रूपं गुणः तस्य आश्रयः किञ्चित् भवति, एवं स्पर्शः गुणः तस्य आश्रयः किञ्चित् द्रव्यम् अवश्यमेव भवति। तर्हि न च अस्य पृथ्वी आश्रयः उद्भूतस्पर्शवतः पार्थिवस्य उद्भूतरूपवत्वनियमात्। इदानीं तत्र प्रश्नः, स्पर्शस्य अनुष्णाशीतस्पर्शस्य आश्रयः कः भवितुम् अर्हति? अत्र पृथ्वी भवितुम् अर्हति वा, जलं भवितुम् अर्हति वा, तेजः भवितुम् अर्हति वा, विभुपदार्थः भवितुम् अर्हति वा, मनः भवितुम् अर्हति वा इति इदानीं चिन्तनं। तर्हि पृथ्वी अनुष्णाशीतस्पर्शस्य आश्रयः पृथ्वी भवितुम् अर्हति वा इति चेत् न भवितुम् अर्हति। सः आश्रयः पृथ्वी अपि न भवितुम् अर्हति, जलमपि न भवितुम् अर्हति, तेजः अपि न भवितुम् अर्हति। स्वभावभेदात् इति वयं वक्तुं शक्नुमः। पृथ्वी पार्थिवपदार्थेषु रूपं वर्तते, उद्भूतरूपं वर्तते, यद् रूपं वयं द्रष्टुं शक्नुमः खलु। पृथ्वी आश्रयः भवति उद्भूतस्पर्शवतः पार्थिवस्य एव पृथ्वी आश्रयः भवति। अतः
अत्र अनुष्णाशीतस्पर्शस्य आश्रयः पृथ्वी नास्ति जलतेजसी अपि जले तत्र स्पर्शः वर्तते सः स्पर्शः शीतस्पर्शः तेजसी उष्णस्पर्शः पृथिव्याम् अपि अनुष्णशीतस्पर्शः वर्तते परन्तु सः स्पर्शः उद्भूतस्पर्शः अस्ति अतः अपि च पार्थिवपदार्थेषु उद्भूतरूपमपि वर्तते उद्भूतरूपं वर्तते इति कृत्वा स्पर्शः अपि वर्तते इति कृत्वा अत्र अनुष्णाशीतस्पर्शः पार्थिवपदार्थेषु न भवितुम् अर्हति तर्हि इदानीं जले तेजसि अपि अनुष्णाशीतस्पर्शः न भवति तर्हि विभुषु अनुष्णाशीतस्पर्शः भवति वा इति चेत् विभुपदार्थः सर्वत्र उपलभ्यते अनुष्णाशीतस्पर्शः सर्वत्र अनुभूयते इति नास्ति खलु अतः अनुष्णाशीतस्पर्शस्य आश्रयः विभुपदार्थः न भवितुम् अर्हति मनः अपि न भवितुम् अर्हति यतोहि मनसि तत्र परमाणुस्पर्शस्य अतीन्द्रियत्वात् परमाणुस्पर्शः अतीन्द्रियः अतः मनसि अपि अनुष्णशीतस्पर्शः न भवितुम् अर्हति तस्मात् यः प्रतीयमानः स्पर्शाश्रयः स वायुः एव इत्युक्ते परिशेषात् इत्युक्ते एकैकं स्वीकृत्य एतदाश्रयः भवितुम् अर्हति वा इति वयं चिन्तयामः चेत् न न न इति यदा वयं निराकुर्मः तदानीम् अन्ततो गत्वा वायुः एव आश्रयः अस्ति अनुष्णाशीतस्पर्शस्य इति वयम् अन्ततो गत्वा परिशेषात् वायुः एव इति वयं निर्णयं कुर्मः वस्तुतः अनुमीयते इदानीं तत्र प्रत्यक्षस्य विषये ननु वायुः प्रत्यक्षस्पर्शाश्रयत्वात् घटवत् इति चेत् न इत्युक्ते अत्र पूर्वपक्षी पृच्छति ननु इति अस्ति खलु पूर्वपक्षी पृच्छति वायुः प्रत्यक्षः अस्ति खलु वायोः प्रत्यक्षं भवति इति वदति किमर्थम् इति चेत् प्रत्यक्षस्पर्शाश्रयत्वात् घटवत् स्पर्शस्य प्रत्यक्षत्वं भवति अतः तस्य स्पर्शस्य यः आश्रयः अस्ति वायुः गुणस्य प्रत्यक्षम् अतः इति कृत्वा तत्र द्रव्यस्य अपि प्रत्यक्षम् इति वदति पूर्वपक्षी आक्षिपति यत् भोः वायुः प्रत्यक्षः अस्ति इति यतः सः प्रत्यक्षस्पर्शस्य आधारः अस्ति इति यथा घटः दृश्यते घटस्य प्रत्यक्षं भवति तद्वत् आश्रयस्य अपि प्रत्यक्षं वायोः प्रत्यक्षं भवति इति वदति तर्हि प्रत्यक्षस्पर्शाश्रयत्वात् प्रत्यक्षस्य स्पर्शस्य आश्रयः अस्मात् कारणात् घटवत् इति चेत् न इति चेत् न उद्भूतरूपवत्वस्य उपाधित्वात् इत्युक्ते नैयायिकाः वदन्ति द्रव्यस्य चाक्षुषत्वप्रत्यक्षं प्रति उद्भूतरूपवत्वम् अनिवार्यं कारणम् इत्युक्ते द्रव्यस्य प्रत्यक्षं चक्षुषा प्रत्यक्षं भवेत् चेत् तत्र किम् आवश्यकम् इति चेत् उद्भूतरूपम् आवश्यकम् इत्युक्ते उद्भूतरूपम् इत्युक्ते यद् वयं द्रष्टुं शक्नुमः स्पष्टं रूपम् अस्ति चेत् वर्णः अस्ति चेदेव वयं तस्य प्रत्यक्षं भवितुम् अर्हति वायौ तु रूपमेव नास्ति अतः कथं तस्य प्रत्यक्षं भवितुम् अर्हति पूर्वपक्षी पृच्छति वायुः प्रत्यक्षस्पर्शाश्रयत्वात् गतवत् इति चेत् न उद्भूतरूपत्वस्य उपाधित्वात् उद्भूतरूपम् अस्ति चेदेव प्रत्यक्षं भवति वायौ उद्भूतरूपं नास्ति अतः तस्य प्रत्यक्षं न भवति यत्र द्रव्यत्वे सति बहिरिन्द्रियप्रत्यक्षत्वं तत्र उद्भूतरूपवत्वम् इति घटादौ साध्यव्यापकत्वम् इत्युक्ते तत्र अदेसाधक व्याप्यव्यापकभावः वर्तते यत्र बहिरिन्द्रियप्रत्यक्षत्वम् अपेक्षितं चेत् अत्र किम् अपेक्षितं यत्र यत्र बहिरिन्द्रियप्रत्यक्षत्वं तत्र तत्र उद्भूतरूपवत्वम् इति व्याप्यव्यापकभावः अथवा एवमपि वक्तुं शक्नुमः यत्र यत्र उद्भूतरूपवत्वं तत्र बहिरिन्द्रियप्रत्यक्षत्वम् इत्युक्ते उद्भूतरूपम् इत्युक्ते स्पष्टं रूपम् अस्ति चेदेव तस्य प्रत्यक्षत्वं भवति इति नियमः अस्ति
इदानीं ततः अग्रे वदति यत् न च एवं सप्तवारिस्त तेजसोः अप्रत्यक्षत्वापत्तिः इष्टत्वात् तस्मात् रूपरहितत्वात् वायुः अप्रत्यक्षः इति। इदानीं कोऽपि पृच्छति तर्हि तप्तजले विद्यमानम् उष्णत्वं तेजः अपि अदृश्यमस्ति खलु। यद् जले यद् औष्ण्यं तत्र तेजसः कणाः सन्ति इति कृत्वा औष्ण्यं यद् अनुभूयते तद् अदृश्यमस्ति, वयं तस्य प्रत्यक्षं नास्ति। तर्हि नैयायिकाः वदन्ति आम्, अस्माकं मते तप्तजले विद्यमानं तेजः, तप्तजले यद् तेजः वर्तते तस्य प्रत्यक्षं न भवति, केवलं स्पर्शेन अनुमीयते एतत्तु अस्माकम् इष्टापत्तिः एव, एतदेव अस्माकम् इष्टमस्ति। जले यद् औष्ण्यं वर्तते तस्य प्रत्यक्षं नास्ति, तत्र स्पर्शेनैव अनुभूयते इति वदति। तर्हि इदानीं तत्र वायुः अपि तथैव, वायौ रूपं नास्ति, उद्भूतरूपं नास्ति, अतः वायोः प्रत्यक्षं न भवितुम् अर्हति। यत्र अन्यत्र यथा अस्ति तथैव अत्रापि उद्भूतरूपं नास्ति चेत् तस्य प्रत्यक्षं न भवितुम् अर्हति, अतः वायुः अप्रत्यक्षः इति अस्ति। इत्युक्ते तप्तजले इत्युक्ते जले यद् औष्ण्यम् अस्ति, उष्णजले तत्र अग्नेः कणाः सन्ति, तत्र अप्रत्यक्षापत्तिः इति अत्र उक्तं। प्रत्यक्षं न भवति इति प्रसङ्गः, यः प्रसङ्गः जले यद् औष्ण्यम् अस्ति तस्य प्रत्यक्षं न भवति, स्पर्शेनैव अनुभूयते, तर्हि तत्तु अस्माकम् इष्टापत्तिः अस्ति। इत्युक्ते तदेव इष्टं, तत्र औष्ण्यस्य प्रत्यक्षं मा भवतु इत्येव अस्माकं मतमस्ति। तस्मात् वायोः रूपरहितत्वम्, अतः अन्तिमनिष्कर्षः एषः अस्ति, रूपस्य अभावात् वायोः प्रत्यक्षं न भवति, स केवलं स्पर्शानुमेयः एव अस्ति इति अत्र उक्तम्। इतोपि तत्र वायोः विषये अस्ति, तद् अनन्तरं वयं पश्यामः। अत्र एकं स्पष्टीकर्तुम् इच्छामि। तत्र पूर्वं तत्र उक्तमस्ति मनः अनुष्णशीतस्पर्शस्य आश्रयः भवितुमर्हति वा इति चेत् मनसः परिमाणं परमाणुपरिमाणं वर्तते, सूक्ष्मतमं परिमाणं वर्तते। परमाणुस्पर्शस्य अतीन्द्रियत्वं वर्तते। वायव्यः स्पर्शः अस्ति, सः उष्णशीतस्पर्शः, तस्य अनुभवः अस्ति। अतः मनः अपि मनसः परिमाणं न्यायानुसारम् अणुपरिमाणं, इत्युक्ते कस्यचित् द्रव्यस्य प्रत्यक्षं भवेत् चेत् तत्र उद्भूतरूपं भवेत्, अपि च महत्परिमाणं भवेत्। मनः तु परिमाणं नास्ति, अतः तत्र अनुष्णशीतस्पर्शः मनसि न भवितुमर्हति। वायौ यः स्पर्शः अस्ति तस्य वयं शरीरेण अनुभोक्तुं शक्नुमः। यदि मनसः स्पर्शः अभविष्यत् तर्हि तस्य अनुभवः कदापि न अभविष्यत्, यतः परमाणुपरिमाणयुक्तस्य वस्तुनः स्पर्शः इन्द्रियैः ग्रहीतुं न शक्यते, अतः परिशेषात् सः स्पर्शः वायोः एव इति सिद्ध्यति। मनः परमाणुवत् सूक्ष्मं भवति, सूक्ष्मवस्तूनां स्पर्शः इन्द्रियैः ज्ञातुं न शक्यते, अस्माभिः तु वायोः स्पर्शः अनुभूयते खलु, अतः अयं स्पर्शः मनसः नास्ति अपि तु वायोः एव इति वयं वक्तुं शक्नुमः इति तत्र वायोः निरूपणम्। इतोपि किञ्चित् अस्ति, तद् अनन्तरं पश्यामः। धन्यवादः, नमस्कारः।